पञ्चषष्टितमः सर्गः। अन्तःपुराक्रन्दः। अथ रात्र्यामतीतायां प्रातरेवापरेहनि बन्दिनः पर्युपातिष्ठन् तत्पार्थिवनिवेशनं सूताः परमसंस्कारामागधाश्चोतमश्रुताः गायनास्तुतिशीलाश्च निगदन्तः पृथक् पृथक् राजानं स्तुवतां तेषामुदात्ताभिहिता शिवाम् प्रासादाभोगविस्तीर्णः स्तुतिशब्दो व्यजृम्भत ततस्तु स्तुवतां तेषां सूतानां पाणिवादकाः आपदानान्युदाहृत्य पाणिवादानवादयन् तेन शब्देन विहगाः प्रतिबुद्धा विवस्वनुः शाखास्थाः पञ्चरथ्याश्च ये राजकुलगोचराः व्यारताः पुण्यशब्दाश्च वीणानां चापि निस्वनाः आशीर्गेयञ्च गाथानां पूरयामास वेश्मतत् ततः शुचिसमाचाराः पर्युपस्थानकोविदाः स्त्रीवर्षवरभूयिष्ठा उपतस्थुर्यथा पुरं हरिचन्दनसंस्पृक्तमुदकं काञ्चनैर्घटैः आनिन्युस्नानशिक्षाज्ञा यथा कालं यथाविधि मङ्गलालम्भनीयानि प्राश्नीयान्युपस्करान् उपानिन्युस्तथाप्यन्याः कुमारी बहुला स्त्रियः सर्वलक्षणसम्पन्नं सर्वं विधिवदर्चितं सर्वं सुगुणलक्ष्मीवत् तद्बभूवाभिहारिकं तत्तसूर्योदयं यावत् सर्वं परिसमुत्सुकं तस्थावनुसम्प्राप्तं किं स्विदित्युपशङ्कितम् अथ या कोसलेन्द्रस्य शयनं प्रत्यनन्तराः तास्त्रियस्तु समागम्य भर्तारं प्रत्यबोधयन् तथाप्युचितवृत्तास्ता विनयेन नयेन च न ह्यस्य शयनं स्पृष्ट्वा किञ्चिदप्युपलेभिरे तास्त्रियस्वप्नशीलज्ञाश्चेष्टासञ्चलनादिशो तावेपथुपरीताश्च राज्ञः प्राणेषु शङ्किताः प्रतिस्तोतस्तृणाग्राणां सदृशं सञ्चकम्पिरे अथ सन्देहमानानां स्त्रीणां दृष्ट्वा च पार्थिवं यत्तदाशङ्कितं पापं तस्य जज्ञे विनिश्चयः कौसल्या च सुमित्रा च पुत्रशोकपराजिते प्रसूप्तेन प्रबुध्येते यथा खालसमन्विते निष्प्रभा च विवर्णा च सन्ना शोकेन सन्नता न व्यराजत कौसल्या तारेव तिमिरावृता कौसल्यानन्तरं राज्ञः सुमित्रा तदनन्तरं न स्म विभ्राजते देवी शोकाश्चुलुलितानना ते च दृष्ट्वा तथा सुप्ते उभे देव्यौ च तं नृपं सुप्तमेवोत्कटप्राणमन्तःपुरमदृश्यत ततः प्रचुक्रुशुर्दीना सस्वरन्तां वराङ्गनाः करेणव इवारण्ये स्थानप्रच्युतयूथपाः तासामाक्रन्दशब्देन सहसोत्कटचेतने कौसल्या च सुमित्रा च त्यक्तनिद्रे बभूवतुः कौसल्या च सुमित्रा च दृष्ट्वा स्पृष्ट्वा च पार्थिवं हानाथेति परिकृष्य पेततुर्धरणीतले सा कोसलेन्द्रदुहिता वेष्टमाना महीतले न बभ्राजरजोध्वस्ता तारेव गगनाच्युता नृपे शान्तगुणे जाते कौसल्यां पतितां भुवि आपश्यंस्तास्त्रियः सर्वा हता नागवधूमिव ततः सर्वा नरेन्द्रस्य कैकेयी प्रमुखाः स्त्रियः रुदन्त्यः शोकसन्तप्ता निपेतुर्गतचेतनाः ताभिः स बलवान्नाथः क्रोशन्तीभिरनुद्रुतः येन स्फीरीकृतं भूयास्तद्गृहं समनादयत् तत्परित्रस्तमसम्भ्रान्तं पर्युत्सुकुजनाकुलं सर्वस्तुमूलक्रन्दं परितापार्तबान्धनं सद्यो निपतितानन्दं दीनविक्लबदर्शनं बभूव नरदेवस्य सद्मदिष्टान्तमीयुषः अतीतमाज्ञायतु पार्थिवर्षभं यशस्विनं सम्परिवार्य पत्न्यः वृषं रुदन्त्यः करुणं सुदुःखिताः प्रगृह्य बाहुव्यलपन्ननाथवत् इत्यार्षे श्रीमद् रामायणे वाल्मीकिये आदिकाव्ये चतुर्विंशतिसहस्रिकायां संहितायाम् अयोध्याकाण्डे अन्तःपुराक्रन्दो नाम पञ्चषष्टितमः सर्गः। जानकीकान्तस्मरणं जय जय राम राम।